मंगलम योगेन चित्तस्य पदेन वाचां पदेन वाचा मलं शरीरस्य च वैद्यकेन योगाकरोत्तं प्रवरं मुनीनां प्रवरं मुनीनां पतञ्जलि प्राञ्जलिरानतोऽस्मि। हाँ, तत्र इदानीं यदि अतपराणां प्रवृत्त्यसंज्ञा उच्यते तर्हि सः चिन्तयति तपरकरणेन प्लुतस्य व्यावृत्तिर्जाता, अतः तपरकरणं मास्तु, तपरं निष्कास्य सूत्रं पठित्वा सर्वेषां प्रवृत्त्यसंज्ञा भवति खलु इति सः पृच्छति। भोः नास्ति, तदानीमपि दोषः अस्ति। कः दोषः? एवमप्येकार एकः सवर्णान् गृह्णीयात्, ईकार उकारो न गृह्णीयाताम्। यतोहि ईकार उकारयोः माहेश्वरसूत्रे पाठः नास्ति, माहेश्वरसूत्रे पठिताः एव सवर्णान् गृह्णन्ति। किं कारणम् अनन्त्वादित्युत्तरं दत्तम्। ततः परं यदि पुनर्ह्रस्वानाम् अतपराणां प्रवृत्त्यसंज्ञा उच्यते, इदानीं सः सम्यक् विचिन्त्य प्रश्नं पृच्छन् अस्ति। ह्रस्वस्य कृते वदामः इ उ ए द्विवचनं प्रवृह्यम् इति वदामः। तत्र दकारः उच्चारण आनुकूल्यार्थम् इदुदेत् इति पठ्यते। ईदूदेत् इति न पठ्यते, इदुदेत् इति वदामः। तर्हि इष्टसिद्धिर्भवति। कथमित इष्टसिद्धिर्भवति इति चेत् इकारः माहेश्वरसूत्रे पठितः, उकारोऽपि माहेश्वरसूत्रे पठितः, एकारोऽपि माहेश्वरसूत्रे पठितः। एते सवर्णान् गृह्णन्ति। सवर्णान् यदा गृह्णन्ति तदानीं प्लुतस्यापि प्रवृत्त्यसंज्ञा सिद्धा भवति। तस्मात् प्लुतस्य प्रवृत्त्यसंज्ञया अग्नि इति इत्यत्र प्लुतश्रवणेन प्रकृतिभावसिद्धो भवति इति प्रयोजनं। साधितं खलु इष्टम् इति प्रश्ने भोः प्लुतस्य प्रवृत्त्यसंज्ञा साधिता, सम्यक्, परन्तु यत्र नापेक्षितमासीत् तत्रापि प्रवृत्त्यसंज्ञां साधितवान् भवान्। कुत्र भोः? अकुर्वहि अत्र ह्रस्वैकारे मया प्रवृत्तिसंज्ञा अपेक्षिता इति नैव पृष्टं, प्लुते अपेक्षिता इत्युक्तं। भवता तु इदानीं ह्रस्व उकारेऽपि प्रवृत्तिसंज्ञा साधिता इति दोषः। तर्हि अत्रापि इदानीं सन्धिर्न स्यात् इत्युक्तम्। अतः तर्हि किं कर्तव्यं? पक्षत्रयमासीत्, दीर्घाणां तपराणां प्रवृत्त्यसंज्ञा अथवा दीर्घाणाम् अतपराणां प्रवृत्त्यसंज्ञा अथवा ह्रस्वाणाम् अतपराणां प्रवृत्त्यसंज्ञा। त्रिषु पक्षेषु सर्वत्रापि दोषः तथैव प्राप्तः, सर्वत्रापि दोषः प्राप्तः एव। तर्हि कः पक्षः स्वीकर्तव्यः? इदानीम् एवमेव खलु भवति, मार्गत्रयमस्ति कुत्रचित् गन्तुं, सर्वेपि कण्टकाकीर्णाः, सर्वत्रापि कण्टकमस्ति, गन्तुं क्लेशः। तर्हि किं मया स्वीकर्तव्यम् इति चेत् यत्र किञ्चित् कण्टकस्य न्यूनता तत् स्वीकर्तव्यं। तद्दु तत्रापि भाष्यकारः तथैव एकं मार्गं चित्वा अत्र वदति। तस्मात् दीर्घाणामेव तपराणां प्रवृत्त्यसंज्ञा वक्तव्या। एतदेव इदानीं सिद्धान्तभाष्यम्। दीर्घाणामेव तपराणां प्रवृत्त्यसंज्ञा वक्तव्या। वक्तव्या इत्युक्ते नूतनतया वक्तव्या इति न, यदस्ति तदेव इत्याशयः। तथैव अस्ति सूत्रम्, ईदूदे द्विवचनं प्रवृह्यम् इति सूत्रमस्ति। तर्हि दीर्घाणां तपराणां प्रवृत्त्यसंज्ञा उच्यते। भोः पूर्वं मया पृष्टं खलु, दीर्घाणां तपराणां प्रवृत्त्यसंज्ञा उच्यते चेत् प्लुतानां प्रवृत्त्यसंज्ञा न प्राप्नोति। किमर्थम्? अतत्कालत्वात् इति उक्तं खलु मया इति प्रश्ने, भोः मयापि उक्तं खलु प्लुतः असिद्धः इति। प्लुतः असिद्धः, अतः तत्कालत्वात् प्रवृत्तिसंज्ञा भवति इति मयापि उक्तं खलु। भोः तदुपरि मयापि पृष्टं। किं पृष्टं? प्लुतः सिद्धः। कथं सिद्धः? सिद्धः प्लुतः स्वरसन्धिषु इत्युक्तं खलु मया इति प्रश्ने तत्सर्वम् अत्र पुनरुच्चारणं कृत्वा तस्य उत्तरं स्वयं लिखति। पश्यन्तु, दीर्घाणाञ्च उच्यमाना प्लुतानां न प्राप्नोति इति तस्य प्रश्नः। एवं तर्हि किन्न एतेन यत्नेन यत् सिद्धः प्लुतः स्वरसन्धिषु इति असिद्धः प्लुतः, मया तद् नैव स्वीक्रियते भोः। प्लुतः प्रवृह्य अचिनित्यमित्यत्र प्लुतग्रहणेन सिद्धः प्लुतः
सतो हि कारिणः कार्येण भवितव्यम् इति यदद्यदुक्तं तत्सर्वं भवान् वैप् करोतु, ततः निष्कासयतु, तत्सर्वं मास्तु इदानीं। तर्हि कथं भोः इति प्रश्ने इदानीम् असिद्धः प्लुतः, प्लुतस्य असिद्धत्वात् तस्यासिद्धत्वात् तत्काला एव भवन्ति। यः इदानीं द्विमात्रिकस्य स्थाने त्रिमात्रिकः आगतः सः त्रिमात्रिकः असिद्धः इति कृत्वा सूत्रदृष्ट्या इदानीं द्विमात्रिकः एव अस्ति, तमेव पश्यन् सूत्रं प्ररक्ष्यसंज्ञां करोति। कथं यत्तज्ज्ञापकमुक्तं प्लुतः प्ररक्ष्या अचि इति। भोः तत् किं करणीयं, भवता ज्ञापकं खलु उक्तमासीत्, एतद् ह्यः दृष्टमस्माभिः। प्लुतः प्ररक्ष्याचि नित्यमित्यत्र प्लुतग्रहणाद् आश्रयात् सिद्धत्वं भवति, सतो हि कारिणः कार्येण भवितव्यमिति। भोः तथा न, तत्र किञ्चित् व्यत्ययः क्रियते। प्लुतभावी प्रकृत्या इत्येतमेतद् विज्ञायते। यः प्लुतभावी, यस्य स्थाने अग्रे प्लुतः भविष्यति सः प्रगृह्यसंज्ञको भवति, सः सिद्धः भवति। एवञ्च किं जातं, प्लुतभावी अग्नि इति इत्यवस्थायाम् अग्नि इति द्विवचनमस्ति, द्विमात्रापि अस्ति, परन्तु अस्य अग्रे प्लुतः त्रिमात्रा भविष्यतीति कृत्वा इदानीमेव प्रकृतिभावः क्रियते। सत्यं वा? यथा मया तत्र शिशोः उदाहरणमेकं ह्यः दर्शितं, तर्हि त्रिमात्रिकः अस्य स्थाने अग्रे भविष्यतीति विचिन्त्य इदानीमेव प्रकृतिभावः क्रियते इत्युक्तम्। तदानीं पुनः तत्र प्रश्नः पृष्टः, कथं यत्तत् प्रयोजनमुक्तं भोः सिद्धः प्लुतः स्वरसन्धिषु इत्यस्य एकं प्रयोजनं भवता दर्शितम्। किं प्रयोजनम्? अतोरोरप्लुतादप्लुते इति सूत्रे अतोरोः अप्लुते इत्येतावदेव क्रियते चेदिष्टं सिद्ध्यति। अप्लुतादप्लुते इत्येतत् न कर्तव्यं भवति इति प्रयोजनं दर्शितं, तद् कथं साध्यते भवता इति चेत् भोः तद् नैव साध्यते, नैव साध्यते। इत्युक्ते किम् इति चेत् भोः अतोरोरप्लुतादप्लुते इति सूत्रं यदि पाणिनिना, यदि न कृतमस्ति, यदि पाणिनिना अतोरोः अति इति कृतं स्यात्, अतोरोरति इति किमपि कृतं स्यात्, तर्हि मया किं कर्तव्यमासीत्, अप्लुतादप्लुतेति नूतनतया योजनीयं भवति स्म इदानीं। सत्यं वा? यदि सिद्धः प्लुतः स्वरसन्धिषु इति मया न स्वीक्रियते तर्हि अप्लुतादप्लुते इति पदद्वयम् अतोरोः इति सूत्रे योजनीयं भवति स्म, परन्तु पाणिनिस्तु स्वयं योजितवान्। क्रियते तन्न्यास एव, तदेव कृतमस्ति भो पाणिनिना। पश्यन्तु, क्रियते तन्न्यास एव अप्लुतादप्लुते इति। तस्मात् भवता यत् प्रयोजनविषये शङ्का क्रियते तदपि नास्ति। तस्मात् अप्लुतादप्लुते इत्येतत् स्वयं गृहीतमस्ति, अतः तद् करणीयमित्यपि दोषो नास्ति। तस्मात् किमुक्तं, असिद्धः प्लुतः, प्लुतः सिद्धः एव न भवति इति पक्षः एव उपस्थापितः। तत्र पुनरेकः प्रश्नः, एवमपि यत् सिद्धे प्ररह्य कार्यं तत् प्लुतस्य न प्राप्नोति अणोप्ररह्यस्यानुनासिक इति नूतनमेकं कार्यं पृच्छन् अस्ति। किं कार्यमेतत् नूतनम् इति चेत्, नूतनं किं कार्यं, किम् एतद् भवद्भिः दृष्टं वा सूत्रं कदाचित्? अणोप्ररह्यस्यानुनासिकः इति प्रकृतिभावविधायकप्रकरणे अन्तिमं सूत्रमस्ति। किं करोति सूत्रं? यस्य प्रगृह्यसंज्ञा नास्ति, यस्य प्रगृह्यसंज्ञा नास्ति तादृशस्य अणः कृते, अण् कः? अ इ उ वर्णत्रयमेव, अण् इत्यनेन वर्णत्रयं, प्रथमणकारेण प्रत्याहारः। तर्हि यस्य अणः प्रगृह्यसंज्ञा नास्ति, अस्ति न, यस्य अणः प्रगृह्यसंज्ञा नास्ति तस्य पदान्ते वर्तमानस्य अनुनासिकः अनेन सूत्रेण विधीयते। सूत्रं कथमस्ति? अणः अप्रगृह्यस्य अनुनासिकः। अप्रगृह्यस्य इत्युक्ते प्रगृह्यं वर्जयित्वा
यः प्रगृह्यसंज्ञकः नास्ति तादृशः यः अण् सः अनुनासिकरूपधर्मं प्राप्नोति। यथा दधि दधि दधिनी दधीनि इति अस्ति। तत्र दधि इति प्रथम एकवचनम्। अस्य इकारस्य प्रगृह्यसंज्ञा केनापि न दत्ता, यतोहि ह्रस्व इकारस्य प्रगृह्यसंज्ञा नास्ति। अतः अत्र रूपद्वयं वक्तुं शक्यते। दधि इति अनुनासिकः, दधि इति निरनुनासिकः इति रूपद्वयसाधनं भवति। यस्य तु प्रगृह्यसंज्ञा अस्ति तस्य अयम् अनुनासिकः न भवति। यथा अग्नि अग्निः अग्नि इति द्विवचनम्। अस्मिन् द्विवचने ईदूदे द्विवचनं प्रगृह्यमित्यनेन प्रगृह्यसंज्ञा वर्तते, अतः तस्य अनुनासिकः न भवति, अग्नि इति रूपम्। अस्य भाष्यकारस्य कः प्रश्नः इति चेत्, भोः भवता इदानीं किमुक्तम्? असिद्धः न भवति इत्युक्तम्। प्रगृह्यः प्लुतः असिद्धः भवति, सिद्धः न भवति। प्लुतस्य असिद्धत्वात् तत्कालाः एव भवन्ति इति भवता किञ्चिदेव मुक्तम्। भोः तर्हि प्लुतस्य यदि भवता प्रगृह्यसंज्ञा न उच्यते, प्लुतस्य प्रगृह्यसंज्ञा यदि न उच्यते, तर्हि अग्नि इति द्विवचनस्य प्लुतस्य, अग्नीति द्विवचनस्य प्लुतस्य किं न प्राप्नोति? अनुनासिकप्रतिषेधः न प्राप्नोति इति प्रश्नः। अत्र कः प्रश्नः, कः पक्षः इत्युक्ते कार्यकालपक्षः। अत्र लिखितमस्ति, पश्यन्तु। कार्यकालपक्षमाश्रित्य आह इति। कार्यकालपक्षे किं भवति? अणोप्ररक्ष्यस्यानुनासिकः इति सूत्रं गत्वा ईदूदे द्विवचनं प्ररक्ष्यमिति सूत्रम् उपविशति। तर्हि कार्यकालपक्षे ईदूदे द्विवचनं प्ररक्ष्यमिति सूत्रस्य स्थानं किम्? अणोप्ररक्ष्यस्यानुनासिकः इति सूत्रस्थानम्। अणोप्ररक्ष्यस्यानुनासिकः इति सूत्रं तावत् बहु अग्रे अस्ति, त्रिपाद्याम् अन्ते अस्ति। तस्य प्रागेव प्लुतविधानमस्ति। प्लुतविधानम् अष्टमे तृतीये भवति, अयम् अनुनासिकस्तावत् अष्टमे चतुर्थे अस्ति। तर्हि पूर्वं प्रति परशास्त्रमसिद्धं, परं प्रति पूर्वशास्त्रं तु सिद्धम्। तर्हि इदानीमेवमस्ति, अत्र प्लुतविधानम्, इतोपि प्रागासीत् अणोप्ररक्ष्यस्यानुनासिकः इति, तस्य अग्रे अस्ति क्षन्तव्यः ईदूदे द्विवचनं प्ररक्ष्यमिति, तस्य प्रागासीत्, तस्य अनन्तरमस्ति अणोप्ररक्ष्यस्यानुनासिकः, मध्ये अस्ति प्लुतविधायकं सूत्रं। वाक्यस्य टेः प्लुत उदात्तः प्रत्यभिवादे शूद्रे इत्यादि सूत्राणि मध्ये सन्ति। अत्र यदा ईदूदे द्विवचनं प्ररक्ष्यमिति सूत्रं भवति तदा एतत् सूत्रं न ज्ञायते। परन्तु इदं सूत्रं कार्यकालपक्षे यदा पुरतः गत्वा तिष्ठति, पुरतः इत्युक्ते कुत्र? अणोप्ररक्ष्यस्यानुनासिकः इति सूत्रं गत्वा उपविशति, तदानीं तु अणोप्ररक्ष्यस्यानुनासिकः इत्यस्य कृते इदं सूत्रं, किं सूत्रं? प्लुतविधायकं सूत्रं सिद्धमस्ति इति कृत्वा ईदूदे द्विवचनं प्ररक्ष्यमिति सूत्रस्य कृतेपि कः सिद्धः भवति? प्लुतः सिद्धः भवति। यदि प्लुतः सिद्धः भवति तर्हि ईट् इति तपरकरणं कृतमस्ति, तर्हि तपरकरणं कृतमस्ति चेत् त्रिमात्रिकस्य प्ररक्ष्यसंज्ञा न प्राप्नोति अनुनासिकप्रतिषेधकरणसन्दर्भे। तर्हि अनुनासिकप्रतिषेध्यत्वेन प्लुतः उपस्थितः न भवति चेत् प्लुतस्य प्ररक्ष्यसंज्ञा नास्ति, अतः अग्नि इत्यत्रापि अनुनासिकः स्यात् इति प्रश्नः। पश्यन्तु, एवमपि यत् सिद्धे प्ररक्ष्यकार्यं तत् प्लुतस्य न प्राप्नोति अणोप्ररक्ष्यस्यानुनासिक इति कार्यकालपक्षाश्रयणेन प्रश्नः पृष्टः। इदानीं भाष्यकारः सर्वस्यापि समाधानं करोति। भोः एवं सर्वं न चिन्तनीयं, मया कार्यकालपक्षः नैव स्वीक्रियते, अत्र यथोद्देशपक्षः एव इति समाधानं करोति।
एवं तर्हि किन्न एतेन कार्यकालं संज्ञापरिभाषमिति यथोद्देशं संज्ञापरिभाषमिति एवं पक्षद्वयमाश्रित्य मया यथोद्देशपक्षे समाधानं क्रियते, भवान् कार्यकालपक्षे प्रश्नं पृच्छति, अहं कार्यकालपक्षे समाधानं करोमि, भवान् पुनः यथोद्देशपक्षे प्रश्नं पृच्छति। एवम् एतत् समाधानं कर्तुं न शक्यते। अतः अहं किं करोमि, अत्र च असौ असिद्धः तस्यासिद्धत्वात् तत्काला एव भवन्ति, यथोद्देशपक्षेण सर्वं समाधास्यामि। यथोद्देशपक्षे सूत्रं सर्वं तत्र तत्रैव स्थाने तिष्ठति, अन्यत्र न गच्छति। यदि अन्यत्र न गच्छति तर्हि ईदुदे द्विवचनं प्रर्ह्यमिति सूत्रस्य कृते कदापि प्लुतः सिद्धः न भवति। प्लुतः सिद्धः न भवति चेत् प्लुतमपि पश्यत् सूत्रं दीर्घः इत्येव विचिन्त्य प्रगृह्य संज्ञां करोति, अतः कोऽपि दोषो नास्ति। अतः पूर्वं यः प्रश्नः पृष्टः स्मरन्ति वा, किमर्थम् ईदादीनां तपराणां प्रगृह्य संज्ञा क्रियते इति पृष्टः। तस्य किं प्रयोजनमुक्तम्, लुतानां तत्कालस्य ग्रहणं यथा स्यात् तथैव समाधानं दत्तं। तस्मादिदानीं तपराणां प्रगृह्य संज्ञायां क्रियमाणायामपि तत्र ईदूदिति विषये तपरकरणस्य किमपि प्रयोजनं नास्ति। एकारस्य विषये तपरकरणस्य प्रयोजनमस्ति प्लुतव्यावृत्तिरूपं। यदि प्लुतव्यावृत्तिः सिद्ध्यति अथवा जातिपक्षाश्रयणेन वा असिद्धः प्लुतः इति कृत्वा प्लुतं पश्यदपि सूत्रम् अयं दीर्घः इति विचिन्त्य तस्यैव कृते प्रगृह्य संज्ञां करोति। यतोहि अत्र सर्वत्रापि कः पक्षः, यथोद्देशं संज्ञापरिभाषम् इत्येव पक्षः, न तु कार्यकालं संज्ञापरिभाषमिति। तस्मात् यथोद्देशपक्षः एव अत्र आश्रितः, न तु कार्यकालपक्षः इति कृत्वा न ह्यत्र पक्षे कोऽपि दोषः इति। तपरकरणस्य प्रयोजनम् अस्ति वा न वा इति विषये यत् अधिकरणम् आरब्धम्, अत्र प्रथमम् अधिकरणमिति लिखितं भवति। मया इदानीं भवतां कृते दर्श्यमाने पुस्तके अत्र अथ प्रवृत्य संज्ञा प्रकरणम् अथ तपरपाठप्रयोजनाधिकरणम् इति अस्ति। इदानीं तपरपाठस्य प्रयोजनमस्ति वा न वा, तपरपाठस्य अधिकं किमपि प्रयोजनं नास्ति। एकारविषये केवलं तपरकरणस्य प्रयोजनं भवितुमर्हति। यदि तपरकरणं क्रियते तर्हि प्लुतस्य प्रगृह्य संज्ञा न प्राप्नोति इति प्रश्नः पृष्टः। प्लुतस्य असिद्धत्वात् तत्कालाः एव भवन्ति, अतः प्रगृह्य संज्ञापि प्राप्नोति इत्येवं रूपेण तस्य समाधानं कृत्वा एतत् प्रथमम् अधिकरणं समाप्तं गच्छति इति। एतावान् अत्र अस्य भागस्य विचारः। अग्रे भागः अस्ति ईदूदे द्विवचनं प्रगृह्यमित्यत्र सूत्रार्थः कः इति विचारः। सूत्रार्थविचारं वयम् अग्रिमभागे पश्यामः। मङ्गलं कृत्वा प्रश्नाः सन्ति चेत् पश्यामः। योगेन चित्तस्य पदेन वाचां बलं शरीरस्य वैद्यकेन योपाकरोत्थं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि।